గోవింద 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 గోవింద. ఓం నమో వెంకటేశాయ. రేపు రోజు ఉగాది, కొత్త సంవత్సరం ప్రారంభము. మనకు శాస్త్రవాక్యము దినద్వయే వ్యాప్తౌ అలా చెప్పి 2 రోజులో చైత్రశుద్ధ పాటిమగా వచ్చేప్పుడు అవ్యాప్తౌవా పూర్వే గ్రాహ్య. 2 రోజు పాటిమ కొన్ని సందర్భాల్లో వస్తుంది, రాకుండా పోతుంది. అలా ఉండేప్పుడు మొదటి రోజు ఉగాది పరాభవ నూతన సంవత్సరము, మనకు రేపు గురువాసరము. ఈ ఉగాది కొత్త సంవత్సరము అందరికీ బాగా తెలుసును. వేప పువ్వు పచ్చడి అందరికీ తినిపిస్తారు. ఎందుకు అది తినిపిస్తున్నారు అలా అడిగేప్పుడు, ప్రతి ఒక వ్యక్తికి కష్టపడేది చాలా చేదుగా ఉంటుంది. కష్టపడి మన జీవితం బాగా మంచి స్థాయికి రావాలి, అది అలవాటు చేసుకోవాలి. అందుకు ఈ ఉగాది సంవత్సరము వేప పువ్వు మనకు రేపు రోజు అందరికీ వేద ప్రార్థన కూడా జజ్ఞబీజం వృష్టా పర్జన్య పక్తా సస్యగుంసు పిప్పలా ఓషధయస్వధిచరణైజగుంసోపసదనోగ్నిస్వధ్యక్షమంతరిక్షం సుపావః పవమానః సూపస్థానాద్యౌ శివమసౌ తపనయథా పూర్వమహోరాత్రే పంచదశినోర్ధమాసాస్త్రిగుంషినో మాసాః క్లుప్తా ఋతవః శాంతః సంవత్సరః. ఈ కొత్త సంవత్సరము మనకు భక్తులు అందరికీ ఎలా ఉండాలి వేదము ప్రార్థిస్తుంది. మనకు మంచి సస్యాలు, వర్షము, ఆయుర్వేదానికి సంబంధించిన ఔషధి, ఇలా అన్ని విధమైన మంగళం, నిత్య కళ్యాణం, ఇలా ప్రతి ఒక్క వ్యక్తికి ఉండాలి. శాంత సంవత్సరం, పరాభవ సంవత్సరంలో అందరికీ ఆదాయము, వ్యయము, రాజపూజ్యం, అవమానం, పంచాంగ పఠనము అందరూ శ్రవణం చేస్తారు. నాకు వ్యయం ఎక్కువ ఉంది, ఆదాయం మేషరాశి ప్రభృతి మీనరాశి పర్యంతం అందరికీ ఆ ఫలితాలు కూడా వింటే కొంతమందికి తక్కువగా ఉంటుంది, కొంతమందికి ఎక్కువగా ఉంటుంది ఆదాయము. అయితే గురువాసరము ఈరోజు ఉగాది ప్రారంభమయ్యే వల్ల గురువాక్యము, శాస్త్రవాక్యము ఎవరికి శ్రద్ధ ఉందో వాళ్ళకి అన్ని విషయాలు భగవంతుడి అనుగ్రహం పొందాలి ప్రార్థిస్తూ ఈ పారాయణం ఈరోజు ప్రారంభం చేస్తాము. ఓం శ్రీ గురుభ్యో నమః. హరి ఓం. ఆప్తి దేవాః దేవా వై యద్ యజ్ఞే యజ్ఞే కుర్వత అకుర్వత తద్ తదసురాః అసురా అకుర్వత అకుర్వత తే దేవాః దేవా ఏతం ప్రాజాపత్యమన్వాహార్యం ప్రాజాపత్యమితి ప్రాజాపత్యం అన్వాహార్యమపశ్యన్ అన్వాహార్యమిత్యనో ఆహార్యం अपश्यन्तं तमन्वाहरन्त अन्वाहरन्त ततः अन्वाहरन्तेत्यनो आहरन्त
ततो देवाः देवा अभवन् परासुराः असुरा यस्यैवम् एवं विदुषः विदुषोऽन्वाहार्यः अन्वाहार्यः क्रियते अन्वाहार्य इत्यनो आहार्यः आक्रियते भवति आक्रियत इत्याक्रियते भवत्यात्मना आत्मना परास्य अस्य भ्रातृव्यो भवति यज्ञेन वै वा इष्टी पक्वेन पूर्ति यस्यैवम् एवं विदुषः विदुषोऽन्वाहार्यः अन्वाहार्यः क्रियते अन्वाहार्य इत्यनो आहार्यः आक्रियते सः आक्रियत इत्याक्रियते स तु त्वेव इष्टापूर्ति प्रजापतेः इष्टापूर्ति प्रजापतेर्भागः प्रजापतेरिति प्रजापतेः भागो हि असीति इत्याह आह प्रजापतिमेव प्रजापतिमिति प्रजापतिम् एव भागधेयेन भागधेयेनेति भागधेयेन समर्थयति अर्थयत्योर्जस्वान् पयस्वानिति इत्याह आहोर्जम् ऊर्जमेव अस्मिन् पयो दधाति प्राणापानौ मे प्राणापानामिति प्राणापानौ मे पाहि समानव्यानौ मे समानव्यानामिति समानव्यानौ मे पाहीति इत्याह आशिषमेव आशिषमित्याशिषम् एतामा आशास्ते शास्ते क्षितः अक्षितोऽसि अस्य अक्षित्यै त्वा मे क्षेष्ठा अमुस्मिन् लोके इति इत्याह आह क्षीयते वै वा अमुस्मिन् लोकेऽन्नम् अन्नमितः प्रदानम् हि इतः प्रदानमितीतः प्रदानम् ह्यमुस्मिन् लोके प्रजा उपजीवन्ति प्रजा इति प्रजाः उपजीवन्ति यत् उपजीवन्तीत्युपजीवन्ति यदेवम् अभिमृशत्यक्षितिम् अभिमृशतीत्यभिमृशति अक्षितिमेव एवैनत् एनद्गमयति नास्य अस्यामुस्मिन् लोकेऽन्नम् अन्नम् क्षीयत इति क्षीयते बर्हिषोऽहम् अहम् देवयज्ञया प्रजावान् देवयज्ञयेति देवयज्ञया प्रजावान् भूयासम् प्रजा
प्रजावानिति प्रजावान् भूयासमिति इत्याह आह बर्हिषा बर्हिषा वै वै प्रजापतिः प्रजापतिः प्रजाः प्रजापतिरिति प्रजापतिः प्रजा असृजत प्रजा इति प्रजाः असृजत तेन तेनैव एव प्रजाः प्रजासृजते प्रजा इति प्रजाः सृजते न राशकंसस्य न राशकंसस्याहम् अहम् देवयज्ञया देवयज्ञया पशुमान् देवयज्ञयेति देवयज्ञया पशुमान् भूयासम् पशुमानिति पशुमान् भूयासमिति इत्याह आह न राशकंसेन न राशकंसेन वै वै प्रजापतिः प्रजापतिः पशून् प्रजापतिरिति प्रजापतिः पशून् सृजत असृजत तेन तेनैव एव पशून् पशून् सृजते सृजतेऽग्नेः अग्ने सृष्टकृतः सृष्टकृतोऽहम् सृष्टकृत इति सृष्टकृतः अहम् देवयज्ञया देवयज्ञयायुष्मान् देवयज्ञयेति देवयज्ञया आयुष्मान् यज्ञेन यज्ञेन प्रतिष्ठाम् प्रतिष्ठाम् गमेयम् प्रतिष्ठामिति प्रतिष्ठा गमेयमिति इत्याह आहायुः आयुरेव एवात्मन् आत्मन् धत्ते धत्ते प्रतियज्ञेन यज्ञेन तिष्ठति तिष्ठति दर्शपूर्णमासयोः दर्शपूर्णमासयोर्वै दर्शपूर्णमासयोरिति दर्शपूर्णमासयोः वै देवाः देवा उज्जितिम् उज्जितिमनो उज्जितिमित्युदजितिम् अनोद उदजयन् अजयन् दर्शपूर्णमासाभ्याम् दर्शपूर्णमासाभ्यामसुरान् दर्शपूर्णमासाभ्यामिति दर्शपूर्णमासाभ्याम् असुरानप अपानुदन्त अनुदन्ताग्नेः अग्नेरहम् अहमुज्जितिम् उज्जितिमनो उज्जितिमित्युदजितिम् अनोद उज्जेषम् जेषमिति इत्याह आह दर्शपूर्णमासयोः दर्शपूर्णमासयोरेव दर्शपूर्णमासयोरिति दर्शपूर्णमासयोः एव देवतानाम् देवतानाम् यजमानः यजमान उज्जितिम् उज्जितिमनो उज्जितिमित्युदजितिम् अनोद उज्जयति जयति दर्शपूर्णमासाभ्याम् दर्शपूर्णमासाभ्याम् भ्रातृव्यान् दर्शपूर्णमासाभ्यामिति दर्शपूर्णमासाभ्याम् भ्रातृव्यानप अपनुदते नुदते वाजपतीभ्याम् वाजपतीभ्याम् वि वाजपतीभ्यामिति वाजपतीभ्याम् व्योहति ऊहत्यन्नम् अन्नम् वै वै वाजः वाजोन्नम् अन्नमेव एवावा अवरुन्धे वृन्धे द्वाभ्याम् द्वाभ्याम् प्रतिष्ठित्यै प्रतिष्ठित्यै यः प्रतिष्ठित्या इति प्रतिष्ठित्यै यो वै वै यज्ञस्य यज्ञस्य द्वौ द्वौ दोहौ दोहौ विद्वान् विद्वान् यजते यजत उभयतः उभयत एव यज्ञम् यज्ञम् दुहे दुहे पुरस्तात् पुरस्ताच्च चोपरिष्टात् उपरिष्टाच्च चैषः
एष वै वा अन्यः अन्यो यज्ञस्य दोहः दोह इडायामन्यः अन्यो यरिः होता यजमानस्य नाम गृह्णीयात् तर्हि ब्रूयादा इमाग्मन्नाशिषः आशिषो दोहकामाः आशिष इत्याशिषः दोहकामा इति दोहकामाः इति सर्गस्तुता एव सर्गस्तुता इति संस्तुताः एव देवता दुहेथो अथो उभयतः अथो इत्यथो उभयत एव यज्ञम् दुहे पुरस्ताच्च चोपरिष्टात् उपरिष्टाच्च रोहितेन त्वाग्निः देवताम् गमयत्विति इत्याह आहैते एते वै देवाश्वा यजमानः देवाश्वा इति देवा अश्वाः यजमानः प्रस्तरो यत् प्रस्तर इति प्रास्तरः यदेतैः प्रस्तरम् प्रहरति प्रस्तरमिति प्रास्तरम् प्रहरति देवाश्वैः प्रहरतीति प्राहरति देवाश्वैरिति देवा अश्वैः एव यजमानकम् सुवर्गम् लोकमिति सुवहागम् लोकम् गमयति विदे ते मुञ्चामि रश्मीनिति इत्याह आहैषः एष वै वा अग्नेर्विमोकः विमोकस्तेन विमोक इति विमोकः तेनैव एनम् मुञ्चति विष्णोः संयोरिति संयोः अहम् देवयज्ञया यज्ञेन देवयज्ञयेति देवयज्ञया यज्ञेन प्रतिष्ठाम् गमेयम् प्रतिष्ठामिति प्रतिष्ठाम् गमेयमिति इत्याह आह यज्ञो वै विष्णुर्यज्ञे यज्ञ एवान्ततः प्रतिष्ठति सोमस्याहम् देवयज्ञया सुरेताः देवयज्ञयेति देवयज्ञया सुरेता रेतः सुरेता इति सुरेताः रेतोऽधिषीयेति इत्याह आह सोमो वै रेतोधास्तेन रेतोधा इति रेतः धाः तेनैव एव रेतः आत्मन् धत्ते त्वष्टुरहम् देवयज्ञया पशूनाम् देवयज्ञयेति देवयज्ञया पशूनाम् रूपम् पुषेयमिति इत्याह आह त्वष्टा वै पशूनाम् मिथुनाना
पशूनागो रूपकृत् रूपकृत्तेन रूपकृदिति रूपकृत् तेनैव एव पशूनागो रूपम् रूपमात्मन् आत्मन् धत्ते देवानां पत्नीरग्निः अग्निर्गृहपतिः गृहपतिर्यज्ञस्य गृहपतिरिति गृहपतिः यज्ञस्य मिथुनं तयोरहम् देवयज्ञया मिथुनेन देवयज्ञयेति देवयज्ञया मिथुनेन भूयासमिति इत्याह आहैतस्मात् एतस्मात् वै मिथुनात् प्रजापतिर्मिथुनेन प्रजापतिरिति प्रजापतिः मिथुनेन अजायत तस्मादेव यजमानो मिथुनेन प्रजायते वेदः वेदोऽसि असि वित्तिरसि असि विधेयेति इत्याह आह वेदेन वै देवा असुराणाम् वित्तम् वेद्यमविन्दन्त तद्वेदस्य वेदत्वम् यद्यत् वेदत्वमिति वेदत्वम् यद्यद्भ्रातृव्यस्य यद्यदिति यत् भ्रातृव्यस्याभिध्यायेत् तस्य अभिध्यायेदित्यभिध्यायेत् तस्य नाम गृह्णीयात् तदेव अस्य सर्वम् वृन्दे घृतवन्तम् कुलायिनम् घृतवन्तमिति घृतावन्तम् कुलायिनको रायस्पोषम् पोषको सहस्रिणम् वेदो ददातु वाजिनमिति इत्याह आह सहस्रम् पशूनाप्नोत्या अस्य प्रजायाम् वाजी प्रजायामिति प्रजायाम् वाजी जायते यः य एवम् वेदेति वेद ध्रुवाम् वै ऋक्ष्यमाना यज्ञो नो अनुऋक्ष्यते यज्ञम् यजमानो यजमानम् प्रजा ध्रुवाम् प्रजा इति प्रजाः ध्रुवामाप्यायमानाम् यज्ञः आप्यायमानामित्याप्यायमानाम् यज्ञो नो अन्वा आप्यायते यज्ञम् यजमानो यजमानम् प्रजा इति प्रजाः आप्यायताम् ध्रुवा घृतेनेति इत्याह आह ध्रुवामेव आप्याययति तामाप्यायमानाम् यज्ञः आप्यायमानामित्याप्यायमानाम् यज्ञो नो हन्वा आप्यायते यज्ञम् यजमानो यजमानम् प्रजापतेः प्रजा इति प्रजाः प्रजापतेर्विभान्
प्रजापतेरिति प्रजापतेः विभान् नाम विभानिति विभान् नाम लोकः लोकस्तस्मिन् तस्मिज्ञस्त्वा दधामि दधामि सह यजमानेन यजमानेनेति इत्याह आहायम् अयम् वै प्रजापतेः प्रजापतेर्विभान् प्रजापतेरिति प्रजापतेः विभान् नाम विभानिति विभान् नाम लोकः लोकस्तस्मिन् तस्मिन्नेव एवैनम् एनम् दधाति दधाति सह यजमानेन यजमानेन रिच्यते रिच्यत इव वै वा एतद्यत् यद्यजते यजते यत् यद्यजमानभागम् यजमानभागम् प्राश्नाति यजमानभागमिति यजमानभागम् प्राश्नात्यात्मानम् प्राश्नातीति प्राश्नाति आत्मानमेव एव प्रीणाति प्रीणात्येतावान् एतावान् वै यज्ञः यज्ञो यावान् यजमानभागः यजमानभागो यज्ञः यजमानभाग इति यजमानभागः यज्ञो यजमानः यजमानो यद्यजमानभागम् यजमानभागम् प्राश्नाति यजमानभागमिति यजमानभागम् प्राश्नाति यज्ञे प्राश्नातीति प्राश्नाति यज्ञ एव यज्ञम् प्रतिष्ठापयति एतद्वै सूयवसतु सोदकम् सूयवसमिति सूयवसम् सोदकम् यत् सोदकमिति सा उदकम् यद्बर्हिश्च चापः आपश्च चैतत् यजमानस्यायतनम् आयतनम् यत् आयतनमित्यायतनम् वेदिर्यत् यत्पूर्णपात्रम् पूर्णपात्रमन्तर्वेदि पूर्णपात्रमिति पूर्णपात्रम् अन्तर्वेदि विनयति अन्तर्वेदीत्यन्तः वेदि विनयति स्वे विनयतीति विनयति स्व एवायतने आयतने सूयवसम् आयतन इत्यायतने सूयवसकम् सोदकम् सूयवसमिति सूयवसम् सोदकम् कुरुते सोदकमिति सा उदकम् कुरुते सदसि असि सन्मे मे भूया इति इत्याह आहापः आभो वै यज्ञ आपः आभोमृतम् अमृतै यज्ञमेव एवामृतम् अमृतमात्मन् धत्ते सर्वाणि वै भूतानि व्रतमुभयन्तमनो उभयन्तमित्युपायन्तम् अनूपा उभयन्ति यन्ति प्राच्यान् दिशि देवाहित्तिजो मार्जयन्तामिति इत्याह आहैषः एष वै दर्शपूर्णमासयोरवभृतः दर्शपूर्णमासयोरिति दर्शपूर्णमासयोः अवभृतो यानि अवभृत इत्यवभृतः यान्येव एनम् भूतानि व्रतमुभयन्तम् उभयन्तमनोभयन्ति उभयन्तमित्युपायन्तम् अनोपयन्ति तैः अनोपयन्तीत्यनो उपयन्ति तैरेव सहावभृतम् अवभृतमित्यवभृतम्
अवैति एति विष्णुमुखाः विष्णुमुखा वै विष्णुमुखा इति विष्णुमुखाः वै देवाः देवाश्छन्दोभिः छन्दोभिरिमान् छन्दोभिरिति छन्दःभिः इमान् लोकान् अनपजय्यम् अनपजय्यमित्यनपाजय्यम् अभ्यजयन् अजयन् यद्विष्णुक्रमान् क्रमदे विष्णुक्रमान् क्रमदे विष्णुः विष्णुरेव एव भूत्वा यजमानश्छन्दोभिः छन्दोभिरिमान् छन्दोभिरिति छन्दःभिः इमान् लोकान् अनपजय्यमित्यनपाजय्यम् अभिजयति जयति विष्णोः क्रमोऽसि अस्य अभिमातिहेत्यभिमातिः आह गायत्री वै पृथिवी त्रैष्टुभमन्तरिक्षम् जागति आनुष्टुभिर्दिशः आनुष्टुभिरित्यानोस्तुभिः छन्दोभिरेव छन्दोभिर्छन्दःभिः एवेवान् लोकान् यथा पूर्वमभिजयति जयति कान्दाय कल्याणनिधये श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् हरिः ओम्।